अंध उपमन्यु गच्छन् कुत्र अपतत् कूपे क्षुधार्त उपमन्यु वने कानि अभक्षत अर्कपत्राणि। उपाध्याय गोरक्षणाय कम प्रेषयति स्म उपमन्युम्। कदाचित् वने भ्रमन् कः समायातः अरण्यगजः। शृगालशिशुः सिंह्या कथं पुत्रः अभवत्। तृतीयः वने भ्रमत अपि तस्य कः हस्तं गतः। रविः विवेकानन्दस्य कस्मिन् पूर्णविश्वासः जातः। रामकृष्णे। उत्तममानवः भवितुं विवेकानन्दः कं पूजयति कथयति। मातरम्। भुवनेश्वरी देवी विवेकानन्दं स्नेहेन किम् आहूतवती। बिल्लू। कः एक विचित्र ग्रहः। पृथिवी। किं परितः आवरणं पर्यावरणं भवति। जगत्। कः अस्माकं पिता। आकाशः। कुत्र वर्णचित्रित मृत्तिकामयूरः तिष्ठति। उट्टजे रक्षाकरण्डके का औषधि आसीत्। अपराजिता। स्पृहयामि खलु दुर्ललिताय अस्मै इति कः उक्तवान्। दुष्यन्तः। नारी कस्य भाग्यं प्राप्नोति। भर्तुः। दशरथः कस्मै द्वौ वरौ दत्तवान्। कैकेय्यै। पित्रा कः यौवराज्ये नियोजितः। भरतः। वने वसतः कति दोषाः सन्ति। बहवः। केषाम् आज्ञया सीता रामेण सह वनं गमिष्यति। गुरुजनानां। कः असाधु कथ्यते। निर्दयः। कीदृशः पुरुषः मृतः स्यात्। दरिद्रः। अहनि अहनि भूतानि कुत्र गच्छन्ति। जमालयम्। कः मूर्खः उच्यते। नास्तिकः। प्रवसतः मित्रं किं। विद्या। एकस्यापि एकस्य युक्त अपि। वसुधैव वसुधा युक्त एव। सिंहोऽपि सिंहः युक्त अपि। नृपयुक्त उद्यते नृपोद्यते। पचति युक्त इति पचतीति। वत्स संबोधने प्रथमा। त्वया बालयमिति विचिन्त्य न हतः। अनुक्ते कर्तरि तृतीया। रामकृष्ण परमहंसं। निकषा शब्दयोगे द्वितीया। प्राणवायु द्वारा जीवनस्य संचारः कुरुद्योगे षष्ठी। रोचते मह्यम एष भद्रमयूरः। रुच्यर्थक धातुयोगे चतुर्थी। गुरुभक्त्या। गुरौ भक्तिः तया। कोपाविष्टः। कोपेन आविष्टः। संसारः एव सागरः तस्मिन्। संसार सागरे। धर्मे आत्मा यस्य सः। धर्मात्मा। महाबरौ कर्मधारय। शक्तिः शक्युक्त क्तिन्। निधातुं नियुक्त धायुक्त तुमुन्। भोजनम भूजुयुक्त ल्यूट्। सीताब भरे हर्षौ। संबोधः संयुक्त बुधयुक्त घंच। त्यक्तव्यम त्यजयुक्त तव्य। स्त्री प्रत्यय। शिक्षक शिक्षिका। ईश्वर ईश्वरी। गच्छत् गच्छन्ति। राजन राज्ञी। भवस्य पत्नी भवानी। बर्तमान गोटे सेट सरीगला पुणी आ गोटे सेट पर आलोचना हम।